सर्वेभ्यो नमो नमः। अनेक दिनान्तरे अहम् आनन्दप्रधानः अद्यास्माकं छात्राणां हिताय च समाजस्य हिताय च बालकानां मङ्गलार्थं देशस्य हिताय च राष्ट्रस्य निर्माणे 10 शब्दाः केवलं 10 शब्दाः तेषाम् अर्थाः तेषां गुणानि तेषां कर्माणि व्याख्याकरणार्थं प्रयासः करिष्यामि। अतः अहं क्रमशः तेषां शब्दाः अर्थाः विविध दृष्टान्तप्रदानं कृत्वा प्रदानं करिष्यामि। सर्वोपरि अहं पृथिवी 10 शब्दाः लिखामि। सर्वोपरि पृथिवी विषये वदामि। पृथिवी धरित्री माता वसुधा वसुमती क्षिति इत्यादयः नाम विख्यातः। पृथिवी अस्मान् किं प्रदानं करोति भवतः सर्वे जानन्ति। पृथिवी अस्माकं माता इव भवति। यादृशः जननी जन्मदात्री भवति तादृशः पृथिवी माता इव भवति। कारणं पृथिवीं क्षितिं कुतः किमर्थं वयं सर्वे माता वदामः। अस्याः कारणं किं? पृथिवी माता इव भाति, माता तुल्यः भाति। कारणं पृथिवी सहिष्णुता गुणं प्रदानं करोति। पृथिवी अस्मान् किं ददाति? पृथिवी अस्मान् किं ददाति? पृथिवी सहिष्णुता गुणं प्रदानं करोति। सदैव सहिष्णु भवतु, सदैव सहिष्णु भवतु। मानवस्य शरीरः विभिन्न समस्यासु परिपूर्णः भवति। अतः सर्वं समस्या निवारण करणार्थं सदैव सहिष्णुता अवलंबनं करणीयं। यः सहिष्णुता अवलंबनं करोति, यः सहिष्णु भूत्वा सर्वं कार्याणि करोति, सः समस्या निवारणं करिष्यति। अतः सदैव सहिष्णुता अवलंबनं करोतु। यादृशः पृथिवी माता सर्वं कष्टं सर्वं दुःखं अस्माकं सह्य करोति। तादृशः सदैव सहिष्णुता प्रदानं करोतु।
सर्वं सर्वं समताभावे पश्यतु, सर्वं समताभावे पश्यतु। अतः पृथिवी आसमान सहिष्णुता गुणं प्रदानं करोति। ततः ततः वृक्ष वृक्ष वृक्षः तरुः आसमान किं प्रदानं करोति? वृक्ष तरुः वृक्षः आसमान परोपकाराय परोपकाराय पुण्याय गुणं प्रदानं करोति। कारणं वृक्षः तस्य पत्रं पुष्पं फलं मूलं काण्डं सर्वं परोपकाराय प्रदानं करोति। वृक्षः फलं स्वयं न खादति, पत्रं स्वयं न खादति, सः सदैव फलं स्वयं न खादति, सः सदैव परोपकाराय पुण्याय परोपकाराय अर्थात परोपकार गुणं प्रदानं करोति। अतः वयं सर्वे किं शिक्षा वृक्षात् कुर्मः? परोपकारं गुणम्। अतः वयं सर्वे किमर्थम् अपरम् उपकारं भविष्यति तादृशकार्याणि कुर्मः। अतः परोपकाराय पुण्याय पापाय परपीडनम्। एकदा महर्षि व्यासदेवः अब्रवीत् किं पापं किं पुण्यं, पापं पुण्यं विषये अब्रवीत् किं परोपकाराय पुण्याय पापाय परपीडनम्। अर्थात यदि भवतः उत्तमः कर्माणि करोति, यदि तव कर्मात् अपरस्य मङ्गलं भवति, तर्हि तादृशः कर्म पुण्यं। तत् कार्याणि परोपकाराय मंगलार्थं हिताय च विनियोगो भवति। अतः तादृशः कर्म पुण्यं कथ्यते, तादृशकर्मं पुण्यं कथ्यते। पापं किं? पापाय परपीडनम्। अपरं कष्टं प्रदानम्, अपरं दुःख प्रदानम्, अपरं यातना प्रदानम्, अपरम अमंगलं चिंतनम अपि पापं भवति। तादृशः कर्मं पापं कथ्यते। अतः वयं सर्वे समाजस्य हिताय च राष्ट्रस्य निर्माणे कर्मं करणीयम्। अतः वृक्षात् वयं सर्वे किं शिक्षा कुर्मः? परोपकाराय कार्यं, परोपकाराय कार्याणि शिक्षा करणीयम्। ततः सूर्य देवता विषये किंचित कथयामि। सूर्य भगवानः, सूर्य अर्कः रविः इत्यादयः
अनेक नामाः सन्ति सूर्यस्य। सूर्य सदैव समता गुणं प्रदानं करोति। तस्य किरण माध्यमेन, तस्य किरणेन सर्व अंधकारं दूरं करोति। सर्व जनानाम् अंधकारम् अपि, लोकानाम् अंधकारम् अपि, पशूनाम् अंधकारम् अपि, वृक्षाणाम् अंधकारम् अपि, अर्थात सूर्यस्य किरणः सर्वस्मिन् स्थाने अत्र तत्र सर्वत्र सूर्यस्य किरणः चलति। सूर्यस्य किरणः सर्वत्र विद्यमानः। अतः सूर्य सदैव समज्ञानं प्रदानं करोति। अर्थात सर्वं समता दृष्टिः समता शिक्षणीयं। यादृशः अर्कः सूर्यः तस्य किरणेन अंधकारं दूरीकरणं करोति, अंधकारं दूरे तिष्ठति। तादृशः ज्ञान रूपी अंधकारं प्रदानं, ज्ञान रूपी आलोक प्रदानं कृत्वा समाजात् मानवात् अंधकारं दूरं करणार्थं प्रयासः करणीयः। ततः चंद्र शशि हिमांशु चंद्रमा चंद्र इंदुः मुकुंद बांधवः इत्यादः चंद्रस्य नाम अस्ति। चंद्रः सदैव शीतलता प्रदानं करोति। चंद्र किं प्रदानं करोति? चंद्रः सदैव शीतलतां प्रदानं करोति। शीतलता माध्यमेन, शीतलता द्वारा सदैव प्रगतिः संभवः। अतः सदैव मने हृदये शीतलता पोषणं करोतु। शीतलता भाव, शालीनता भाव पोषणं करोतु। सदैव शीतलता भावं पोषणं करोतु। फलेन मानवस्य विकासः जायते, विकासः संभवति अपि। ततः जलं बारिः आपः करः नीरः इत्यादयः नामे विख्यातः। जलात् किं शिक्षणीयं? जलम् आपः किं प्रदानं करोति? जलस्य अनेकं गुणम् अस्ति, अनेक गुणानि सन्ति। जलं प्रथमतः जलं किं करोति? जीवानां तृष्णा निवारणं करोति। अस्मान् जलं प्रदानं करोति, फलेन तृष्णा निवारणं भवति। जलं विना जीवनं वृथा। जलं विना सजीवस्य जीवनं मा संभवति। जलं किं कीदृशः गुणं प्रदानं करोति? तृष्णा निवारणम्। अर्थात यदि तृष्णा अस्ति, यदि तृष्णा भवति, जलम् आपः पीत्वा निवारणं वयं सर्वे कुर्मः। अर्थात जलद्वारा तृष्णा निवारणं संभवति, शक्नुवति अपि। ततः पुष्पं सुमनं
पुष्प शब्दस्य को अर्थ सुमनम, सुमनम शब्दस्य को अर्थ पुष्प। पुष्प किं करोति, पुष्पम सुरभि प्रदानं करोति। सुरभि अस्यार्थः किं, सुगंध, सुगंधित, सुगंधित भवतु, अर्थात सुरभि प्रदानं करोति। पुष्पम, पुष्पम किं ददाति, पुष्पम सुरभि प्रदानं करोति, सुगंध प्रदानं करोति। सुगंधम दुर्गंधम, पुष्पः दुर्गंधम न प्रदानं करोति, पुष्पम सदैव सुगंधम प्रदानं करोति। ततः पुष्पम सुगंधम प्रदानं करोति, अतः सदैव ज्ञान रूपी सुगंध द्वारा, ज्ञान रूपी सुगंधम द्वारा जनानां हिते, छात्राणां हिताय च पुष्पस्य सुरभि प्रदानं करोतु, ज्ञान रूपी सुरभि प्रदानं करोतु। ततः पर्वतम, पर्वतम किं प्रदानं करोति, पर्वतात् वयं सर्वे किं शिक्षा ग्रहणं कुर्मः, वयं पर्वतः किं प्रदानं करोति, पर्वतात् स्थिरता, सदैव ऊर्ध्वगामी शिक्षा मिलति। अर्थात पर्वतः सदैव स्थिरता, स्थिरता ऊर्ध्वगामी शिक्षा प्रदानं करोति। पर्वतः सदैव स्थिरता शिक्षा प्रदानं करोति, शिक्षा ददाति। किं भवेत्, किं प्रदानं करोति, किं ददाति, सदैव स्थिरता भवतु, स्थिरता भवतु, अचलम, अचलम न चलम, अचलम, स्थिरता भवतु, सदैव ऊर्ध्वगामी भवतु। अर्थात शिक्षायाः उत्तम कर्म माध्यमेन, सुरभि माध्यमेन सदैव शिखरं, सदैव ऊर्ध्वगामी करोतु। अतः पर्वतात् किं शिक्षणीयं, पर्वतात् स्थिरता, स्थिरता सदैव ऊर्ध्वमुखी भवतु। ततः नदी, नदी, नदी किं शिक्षा प्रदानं करोति, नदी नई इति भाषायां, नई इति भाषायां नदी, नदी सदैव तस्य जलं निम्ने प्रवहति, तस्याः जलं, नदी, नदी किं करोति, तस्याः जलं सदैव निम्नगामी करोति। अर्थात गतस्य शोचः नास्ति, वर्तमानं न भविष्यति, सदैव अग्रे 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 अग्रे, शनैः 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 अग्रे अग्रे जलं गच्छति, तस्याः जलं सदैव निम्न प्रदेशे प्रवहति। अर्थात गतस्य शोचः नास्ति, वर्तमानं न भविष्यति, भवतः सदैव उत्तम कर्माणि करोतु, भवतः सदैव अग्रे अग्रे गच्छतु, सदैव विकासाय, सदैव विकासाय, ज्ञानस्य विकासाय वा उन्नति कृते, उन्नति कृते सदैव अग्रे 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 गमनं करोतु, पश्चात् मा पश्यतु, पूर्ववत् मा भवतु। कीदृशः
कीदृशः जीवनं सफलं भविष्यति, कीदृशः मानवस्य जीवन सार्थकं भविष्यति, तादृशकर्माणि सदैव करणीयम्। अतः जलात् अतः नदी किं प्रदानं करोति, अग्रे अग्रे गच्छतु, पश्चात् मा पश्यतु, गतस्य शोचः नास्ति वर्तमानं भविष्यति। अतीते अतीतस्य घटनावली मा शोचनं करोतु, मा चिन्तनं करोतु, परन्तु कीदृशः आगामी काले कीदृशः भविष्यते उन्नति वयं सर्वे कुर्मः, कीदृशः भवतः उन्नति करिष्यति, तादृश गुणं नदी अस्मान् ददाति। कारणं गतस्य शोचः नास्ति वर्तमानं न भविष्यति। अर्थात अतीते भूतकाले अनेकानि समस्याः आसीत्, न शोचनं करोतु, चिन्ता मा करोतु, वर्तमानं बलिष्ठं कृत्वा वर्तमाने कर्मठ भवित्वा बी एक्टिवनेस इन द प्रेजेंट टाइम। वर्तमाने कर्मठ भवित्वा कीदृशः भविष्यते विकासः सम्भवति, कीदृशः भवतः विकासः शक्नुवति, तादृशकर्माणि तादृशकार्याणि करोतु। किमर्थं? वर्तमाने उत्तमकर्मं कृत्वा, वर्तमाने सक्रिय भवित्वा, वर्तमाने कर्मठ भवित्वा, केवलं वर्तमाने यः जीवति सः भविष्यते आगामी काले विकासः सम्भवति इत्यादयः। अतः नदी सदैव अग्रे अग्रे गमनकरणार्थं विकासकृते शिक्षां प्रदानं करोति। ततः समुद्रः सागरः पारावारः इत्यादयः। समुद्रः सदैव गभीरता शिक्षा प्रदानं करोति। गभीरता एतादृशः मानवः तस्य हृदये अपार ज्ञानस्य सञ्चारं करणीयं। मानवः सदैव विभिन्न पुस्तकादि पठनं कृत्वा गभीर ज्ञानं प्रदानं करोतु। यादृशः समुद्रे असीमित अमापं जलानि सन्ति, अमाप जलं सन्ति, अमापं जलानि, अमापं वारिणि सन्ति। तस्य हृदये अमापं वारिणि सन्ति, अमापं जलानि सन्ति। ततः तस्य जलस्य गभीरता, समुद्रस्य गभीरता अमाप, infinite. We can't measure that. We can't measure quantity water of the sea. समुद्रस्य जल अमापम. We can't measure deep of the sea. समुद्रस्य गभीरता समुद्रस्य गभीरता अमापम, असीमता। अतः सदैव गभीरता भवतु। कीदृशः? गभीर ज्ञानं ग्रहणं करोतु।
ज्ञानी भवित्वा प्रज्ञा भवित्वा प्रवीणं भवित्वा स्वस्य स्वस्य उत्तम गुणानि उत्तम कार्याणि अपरं प्रदानं करोतु। कारणं ज्ञानं शिक्षा अपरं प्रदान द्वारा शिक्षायाः ज्ञानस्य वृद्धि जायते। ज्ञानस्य वृद्धि सदैव विकासः भवति। यादृश भवतः ज्ञानं प्रदानम् अपरं करोति तादृशः ज्ञानस्य विकासो बहुगुणितं भवति। अतः सदैव गभीरता भवतु। सागरः गभीरता गुण प्रदान करोति। अतः वयं सर्वे सागरात् समुद्रात् किं शिक्षणीयं? गभीरता। बी डीप। ततः शिक्षकात् वयं सर्वे सर्वाणि गुणानि शिक्षा कुर्मः शक्नुयामः। सर्वगुणानि शालीनता गभीरता शीलता शिष्टाचारः समता धीरता आलोचना विषयानि जे आसीत् आलोचना विषये जे आसीत् पुनरपि विहरामि। पृथिवी वृक्ष सूर्य चंद्र जल पुष्प पर्वत नदी समुद्र। पृथिवी सहिष्णुता वृक्ष परोपकाराय सूर्य समता अंधकारं दूरीकरणं चंद्र शीतलता जलम तृष्णा निवारणं पुष्पम सुरभि सुगंध प्रदानम पर्वत स्थिरता सदैव ऊर्ध्वगामी नदी अग्रे गमनम विकासः इत्यादि समुद्र गभीरता शालीनता सर्वगुणानि वयं सर्वे शिक्षकात् शिक्षाग्रहणात् वयं सर्वे शिक्षाग्रहणं कुर्मः शक्नुयामः। कारणं शिक्षकः सर्वछात्रान् समलोचनाभ्यां पश्यति। सर्वछात्रान् समता ज्ञानं समता शिक्षा प्रदानं करोति। शिक्षा माध्यमेन छात्राणां कीदृशः मंगलं भविष्यति। एकः शिक्षकः सदैव सर्वछात्रान् समता शिक्षा प्रदानार्थं छात्राणां हिताय च बालानां मंगलार्थं सदैव सर्वं कार्याणि एकः शिक्षकः करोति। अर्थात वयं सर्वे शिक्षकात् सर्वज्ञानानि शिक्षा ग्रहणं कुर्मः। अतः सदैव शिक्षकस्य शिक्षा प्रदानं समये छात्राः सदैव मनोतन सहकारे शिक्षा ग्रहणं कुर्वन्तु श्रवणं कुर्वन्तु पठनं कुर्वन्तु। अतः शिक्षकः सर्वछात्रान् राष्ट्रस्य निर्माणे समाजस्य हिताय च सदैव तत्परः भाति सदैव जाग्रतः। अतः शिक्षकः प्रथमतः
कीदृशः छात्राणाम् उत्तमः भविष्यति तादृश शिक्षा प्रदानं करोति। अतः शिक्षकान् सदैव वयं सर्वे सम्मानं कुर्मः। शिक्षकस्य वाणी, शिक्षकस्य शिक्षा, शिक्षकस्य कर्म सदैव छात्राणाम् उपरि पतति। यादृशः शिक्षकः भवति तादृशः छात्राः अपि भविष्यन्ति। अतः सदैव शिक्षकात् शिक्षा ग्रहण समये तन मन सहकारे धैर्य सहकारे शिक्षा ग्रहणं कुर्वन्तु। शिक्षा ग्रहणं कुर्वन्तु। उत्तम कार्यं करणार्थं सदैव पठनं, चिन्तनं, श्रवणम्, अध्ययनं, लेखनं, कथनं प्रति रुचिपोषणं करोतु। शिक्षकस्य वाणी, शिक्षकस्य आदेशः सदैव पालनं करोतु। फलेन छात्राणां मङ्गलं भविष्यति। अद्य अहं केवलं 10 शब्दाः तेषां व्याख्या कृत्वा अहं किञ्चित् अत्र छात्राणां हिताय च बालकानां मङ्गलार्थं राष्ट्रनिर्माणे किञ्चित् समयं प्रदानं कृत्वा अत्र मम वाणी विरामः करोति। पुनः सर्वेभ्यो नमो नमः। जय श्री जगन्नाथं वन्दे भारतवर्षं। जयतु संस्कृतम्।